तथापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। अद्य रसगंगाधरे रसस्वरूप विषये पंचमं मतं विचारणीयं वर्तते। अद्य यावत् चत्वारि मतानि विचारितानि। तत्र प्रथमं मतम् अभिनवगुप्तादीनां वर्तते, मम्मटादीनां वर्तते। द्वितीयं मतं भट्टनायकस्य अस्ति। एतस्मिन् मतद्वये सहृदयस्य रत्यादिरूपः साधारणीकृतः स्थायी भावः रसः उक्तः। तृतीये मते सामाजिके भावना विशेष दोष महिम्ना उत्पन्नः यह शकुन्तलादि विषयक रतिभावः अनिर्वचनीयः स रसः उक्तः। चतुर्थे मते रस पदार्थः रत्यादिः नोक्तः, अपितु रत्यादीनां ज्ञानं भ्रमात्मकं ज्ञानं यत् वर्तते, रत्यादीनां यः बोधः अस्ति स एव रस पदार्थः कथितः। इदानीं पंचमं मतं वर्तते। इदं पंचमं मतं भट्टलोल्लटस्य अस्ति। काव्यप्रकाशादौ भट्टलोल्लटस्य रसस्वरूप विषयकं यन्मतं वर्तते तस्य किंचित परिष्कारं कृत्वा रसगंगाधरकारः निरूपणं करोति। अत्र ग्रंथः प्रारभते मुख्यतया दुष्यन्तादि गत एव रसः रत्यादिः इति आरभ्य आरोप्यांशे त्वलौकिकः इति यावत् भट्टलोल्लट सम्मत रसस्वरूप निरूपणं वर्तते।
पंक्ति ही अस्ति मुख्यतया दुष्यन्तादिगतः एव रसः रत्यादिः कमनीय विभावाद्यभिनय प्रदर्शन कोविदे दुष्यन्ताद्यनुकर्तरि नटे समारोप्य साक्षात्क्रियते इति एके अपरे। एक शब्दस्य अर्थः मुख्यः अपि भवति, अन्यः अपि भवति, केवलः अपि भवति। एके मुख्यान्य केवलाः इति अमरकोशस्य वचनं वर्तते। तो एके अन्ये, एक शब्दः अन्य पर्यायः, तो अन्ये भट्टलोल्लट प्रभृतयः ये सन्ति ते इति वदन्ति, इति प्रतिपादयन्ति। किं कथयन्ति? रत्यादिः एव रसपदार्थः अस्ति। रसः रत्यादिः, रत्यादिः एव रसः। किन्तु कस्य रत्यादिः रसः? तर्हि उच्यते दुष्यन्तादिगतः। दुष्यन्तादौ यह वर्तते रत्यादिः शकुन्तलादि दर्शनेन जन्यः उत्पन्नः यह लौकिके वास्तवे दुष्यन्ते रत्यादि भावः वर्तते, स एव रसः अस्ति। तो मुख्यतया, मुख्य रूपेण वास्तव रूपेण दुष्यन्तादिगतः दुष्यन्तादीनगतः दुष्यन्तादिषु विद्यमानः रत्यादिः रसः अस्ति। अयं रत्यादिः दुष्यन्तादिषु समवाय संबंधेन तिष्ठति। भट्टलोल्लटस्य इदं मतं यत् वर्तते तत् मीमांसक सम्मतं मतम् इति केचित् कथयन्ति, किन्तु रसचन्द्रिकाकारः निराकरोति यत् रसस्य अत्र यः साक्षात्कारः उक्तः स भ्रमात्मकः प्रोक्तः। मीमांसा मते भ्रमः न भवति। अख्याति ही तत्र वर्तते। ज्ञानद्वयं भ्रमस्थले भवति, इदं रजतम् इत्यादि स्थले रजतस्य स्मरणात्मकं ज्ञानं वर्तते। सुक्तिकायाश्च प्रत्यक्षात्मकं ज्ञानम् अस्ति। अनयोः ज्ञानयोः भेदस्य ज्ञानं न भवति, अग्रह भवति, अतः अख्याति ही उच्यते। ज्ञानद्वयस्य भेदस्य अज्ञानात् एव तत्र सुक्तिकायां रजतस्य ग्रहणाय आदानाय प्रवृत्तिः भवति। अतः रसचन्द्रिकाकारः वदति इदमपि मतं वस्तुतः न्यायमतम् एव अनुसरति। एतदग्रे
न्यायमते साक्षात्कारः प्रत्यक्षं यत् ज्ञानं वर्तते तद्विधं भवति अलौकिकं लौकिकं च। अतः मुख्य रूपेण इदं मतं मीमांसक मतं न अनुहरति, किंतु रसचंद्रिकाकारः अन्ते वदति यत् मीमांसकेषु कुमारिलभट्टः अलौकिकम् अपि प्रत्यक्षं स्वीकरोति। अतः तदाश्रित्य यदि उच्यते तर्हि भवतु नाम, किंतु भट्टलोल्लटस्य मतं न्यायशास्त्रम् अनुहरति। एवं मुख्यतया वस्तुतया दुष्यन्तादौ एव रत्यादिः रसः भवति, किंतु नटः अभिनयं प्रदर्शयति। अतः तस्य अभिनयकलया प्रभाविताः सामाजिकाः भवन्ति। तं नटं दुष्यन्तं मन्वते, सहृदयाः नटं दुष्यन्तं मन्यन्ते। तत्र दुष्यन्तत्वम् आरोपितं भवति नटे। एवं दुष्यन्तगता या वर्तते शकुन्तला विषया रतिः, अथवा दुष्यन्तादिगतः यः वर्तते शकुन्तलादि विषयकः रत्यादि भावः, सोऽपि तत्र आरोपितः भवति। अतः अयं नटः अयं शकुन्तला विषयकरतिमान् इति यः बोधः वर्तते सामाजिकेषु, स बोधः एव आस्वादः उच्यते। यद्यपि नटे शकुन्तला विषया रतिः नास्ति, नटे दुष्यन्तत्वम् अपि नास्ति, किंतु तत्र नटे दुष्यन्तत्वस्य शकुन्तला विषयायाः रतेश्च भ्रमः भवति। यथा शुक्तिकायां रजतस्य भ्रमः, तत्र रजतत्वं शुक्तिकायां प्रतीयते। एवं शुक्तिकायां यथा रजतत्वं आरोपितं भवति, तथैव दुष्यन्तादि गतशकुन्तलादि विषयकरतिः नटे आरोपिता भवति। तरत्यादि भावः यः आरोपितः भवति। इत्थं रसपदार्थ वर्तते वस्तुतः वास्तव दुष्यन्तादिगतः रत्यादिः, किंतु तस्य
रत्यादेः साक्षात्कारः सामाजिकैः नटे क्रियते। प्रत्यक्षं नटे क्रियते तत्र नटे वस्तुतः शकुंतलादि विषयक रत्यादि ही नास्ति, किंतु तत्र अनुभूयते। यथा शुक्तिकायाम असदपि रजतम प्रतीयते। अत्र न्यायमते यत् प्रत्यक्षं भवति तद्विधं भवति। एकं भवति तत्प्रत्यक्षं यत् इंद्रियार्थ सन्निकर्षेण भवति। चक्षुषः घटेन सह यदा संबंधः भवति तदा चक्षुषः सन्निकर्षेण जन्यम् अयं घटः इति यज्ञानं वर्तते तत् लौकिकं प्रत्यक्षम् उच्यते। अत्र इंद्रियार्थ सन्निकर्षः भवति, किंतु न्याय दर्शने अपरम अलौकिकम अपि प्रत्यक्षम उच्यते। त्रिविधम अलौकिकम प्रत्यक्षम उच्यते। तत्र एकम प्रत्यक्षम ज्ञान लक्षण सन्निकर्षेण भवति। सामान्य ज्ञान लक्षण सन्निकर्षेण तद्भवति। यथा चक्षुषा सन्निकृष्टः यः भवति घटः तत्र घटत्वं वर्तते। तस्य घटत्वस्य यद् ज्ञानं भवति तेन घटत्व ज्ञान रूपेण सामान्य सन्निकर्षेण घटत्व ज्ञान रूपेण सामान्य लक्षण सन्निकर्षेण सकलानां घट व्यक्तीनां प्रत्यक्षं नैयायिकैः क्रियते। अतएव घट शब्दस्य शक्तिग्रहः व्यक्तौ स्वीक्रियते। यद्यपि शक्तिग्रह काले सर्वाः घट व्यक्तयः उपस्थिताः न भवन्ति, किन्तु एकोपि घटः उपस्थितः तेन घटेन सह चक्षुषा सन्निकर्षः भवति। तो घटस्य ज्ञानं तु प्रत्यक्षं भवति। एवं घटनिष्ठं यत् वर्तते घटत्वं तस्यापि प्रत्यक्षं भवति। तो घटत्वस्य ज्ञानं यत् अस्ति तदेव सामान्य ज्ञानम उच्यते। तो ज्ञातम घटत्वम अथवा घटत्व ज्ञानम एव सन्निकर्षः सिद्धांत पक्षे। तो घटत्व ज्ञान रूपेण संबंधेन सन्निकर्षेण सकलानां घटानां उपस्थिति भवति। तेषु एव घटेषु अर्थात सर्वासु घट व्यक्तिषु घट शब्दस्य शक्तेः ग्रहः भवति। तो ज्ञान लक्षणः ज्ञानं वर्तते स्वरूपं यस्य अयमेव सन्निकर्षः सामान्य लक्षण सन्निकर्षः उच्यते। अत्र
सामान्य शब्दस्य अर्थः केवला जाति ही नास्ति अपितु समानानां भावः सामान्यं सामान्य शब्देन द्रव्यादीनि अपि गृह्यन्ते। अतएव एकस्य घटवद् भूतलम् इत्यत्र चक्षुसन्निकृष्टे भूतले एकस्य घटस्य यद् ज्ञानं भवति तेन घटज्ञानरूपेण घटः अपि तत्र यद्यपि द्रव्यं किन्तु सामान्य शब्देन स उच्यते। तो घटज्ञानेन अलौकिकेन सन्निकर्षेण सर्वेषां घटवतां भूतलानां प्रत्यक्षं स्वीक्रियते। एवं योगज सन्निकर्षेण यत् ज्ञानं प्रत्यक्षं भवति तदपि अलौकिकम् उच्यते। अत्र किम् अस्ति, सामाजिकस्य चक्षुषा संबद्धः सन्निकृष्टः नटः भवति, तर्हि नटस्य यत् प्रत्यक्षं वर्तते तत्तु लौकिकं प्रत्यक्षम् अस्ति। किन्तु नटे दुष्यन्तत्वस्य एवं दुष्यन्तनिष्ठायाः शकुन्तला विषयायाः रतेश्च यज्ञानं भवति तज्ज्ञानम् अलौकिक प्रत्यक्षम उच्यते। तत्र सुक्तिका रजतस्थले सुक्तिकायां रजतस्य भ्रमात्मकं यज्ञानं भवति तत्र सन्निकर्षः भवति रजतस्मरण रूपं ज्ञानम्। शाकिचिक्य दोषात् रजतस्मरणं भवति। रजतस्मरण रूप ज्ञान लक्षण सन्निकर्षेण तत्र भ्रमः भ्रमात्मकं ज्ञानं जायते। तथैव अत्र सामाजिकेषु काव्येन उपस्थापितस्य दुष्यन्तस्य तद्गतायाश्च तद्गतायाः रतेश्च यज्ञानं वर्तते तज्ज्ञानमेव सन्निकर्षः भवति। अनेन सन्निकर्षेण भ्रमात्मकं ज्ञानं जायते। अयं शकुन्तला विषयक रतिमान, अयं दुष्यन्तः शकुन्तला विषयक रतिमान वर्तते इति भ्रमात्मकं ज्ञानं जायते। यथा इदं रजतम् इति सुप्तौ रजत ज्ञानं भ्रमात्मकं रजत स्मरण रूप ज्ञान लक्षण सन्निकर्षेण जायते तथैव अत्रापि काव्यजन्यं यत् वर्तते दुष्यंत शकुन्तलादि दुष्यन्तस्य स्मरणं तद्गत रतेः स्मरणं या तद्गतस्य रतेः तद्गतायाः रतेः ज्ञानं तेन ज्ञान रूपेण सन्निकर्षेण शकुन्तला विषयक रतिमान अयम् इति बोधः जायते।
सभ्रम सबोधः भ्रमात्मकः वर्तते। एवं दुष्यन्ते रत्यादिः आरोपितः भवति। तो आरोपिता नाम रत्यादीनाम यद् ज्ञानं वर्तते तत् अलौकिकं प्रत्यक्षं वर्तते। नटस्य तु चक्षुषा प्रत्यक्षं भवति। अतएव उक्तम मुख्यतया दुष्यन्तादि गतः एव रस भवति रत्यादि स रत्यादि कमनीय विभावाद्यभिनय प्रदर्शन कोविदे। कमनीयाः रमणीयाः ये विभावादयः भवन्ति विभावानुभाव व्यभिचारिणः तेषां यः अभिनयः अथवा कमनीय शब्दः अभिनयस्य विशेषणम् एतदेव वरं वर्तते समुचितम्। कमनीयः यः भवति रमणीयः च भवति विभावादीनाम् अभिनयः। चतुर्विधः अभिनयः च भवति अनुकरणम्। तस्य अभिनयस्य प्रदर्शने कोविदः विद्वान् दक्षः यः वर्तते नटः। यः नटः दुष्यन्तादीनाम् अनुकर्ता भवति। तो दुष्यन्ताद्यनुकर्तरि दुष्यन्तादीनाम् अनुकर्तरि अभिनेतरि नटे समारोप्य। अत्र समारोप्य पदं वर्तते। तर्हि समारोप्य इति क्रियायाः कर्म किम् अस्ति? तर्हि प्रस्तुतः वर्तते रत्यादिः। तर्हि रत्यादीं समारोप्य इति वक्तव्यम् कि रत्यादीं समारोप्य स समारोपितः रत्यादिः साक्षात् क्रियते सामाजिकैः प्रत्यक्षी क्रियते। यद्यपि यत्र रत्यादि प्रस्तुतः अतः समारोप्य इत्यस्य कर्म रत्यादि एव शब्दतः प्रतीयते। तथापि यत्र दुष्यन्तत्वम् अपि योजनीयम् कि रत्यादिं दुष्यन्तत्वं च आरोप्य साक्षात् क्रियते। यतो हि काव्य प्रकाशे उक्तम तद्रूपतानुसंधानात् नटेपि प्रतीयमानः रत्यादि भावः रसः इति तत्र प्रोक्तम्। यः वास्तवे दुष्यन्ते रत्यादिः विभावेन शकुन्तलादिना जनितः भवति। अनुभावैः कटाक्षादिभिः ज्ञापितः भवति। एवं व्यभिचारिभिः निर्वेदादिभिः पोषितः भवति। स एव रत्यादिः नटे समारोप्यते। यतो हि नटः दुष्यन्तादीनां स्वरूपं धारयति।
तो कमनीय विभावाद्यभिनय प्रदर्शन को विदे दुष्यंताद्यनुकर्तरी नटे समारोप्य साक्षात् क्रियते तर्हि वक्तुं शक्यते सामाजिकैः नटे साक्षात् क्रियमाणः यह नटः रामत्वेन ज्ञातः भवति यतो हि कमनीयान् अभिनयान् स प्रदर्शयति तेन वास्तविक राम रूपेण स प्रतीयते। अतः रामादीनाम् अभिनेतरि अभिनय कला कौशले अभिनय कला कुशले निपुणे नटे आरोपितः यह वर्तते दुष्यंतादिनिष्ठः रत्यादिः स एव रसः उच्यते। वास्तव दुष्यंतादि गतः रत्यादिः नटे आरोपितः भवति। अतः वक्तुं शक्यते नटे आरोपितः यः वर्तते रत्यादिः सो स साक्षात् क्रियते। वस्तुतः तु रस शब्दस्य अर्थः वर्तते दुष्यंतादि गतः एव रत्यादि। तो यद्यपि दुष्यंतादौ एव रत्यादेः प्रतीतिः भवेत् किंतु तथा न भवति नटेपि तस्य प्रतीति भवति। एवं नटे प्रतीयमानः रत्यादिः यह वर्तते स आरोपितः अस्ति। तो दुष्यंतादि निष्ठः रत्यादिः नटे समारोप्य साक्षात् क्रियते। सामाजिकः यम रत्यादिम् आस्वादयति स रत्यादिः आरोपितः वर्तते। यथा सुक्तिकायां रजतस्य साक्षात्कारः यः वर्तते तद् रजतं तत्र आरोपितं भवति। तन्नटे समारोप्य साक्षात् क्रियते। अग्रे उच्यते मते अस्मिन् साक्षात्कारः कीदृशः भविष्यति। तो मते अस्मिन् साक्षात्कारः भवति दुष्यन्तोऽयं शकुन्तला विषयकरतिमान् इत्यादि रूपः। दुष्यन्तोऽयम् उत्साहवान्, दुष्यन्तोऽयं शोकवान् इत्यादि रूपेण तो शकुन्तला विषयक रतिमान् अयं वर्तते दुष्यन्तः इति बोधः भवति। अत्र बोधस्य साक्षात्कारस्य विषयः यः वर्तते रत्यादिः स आरोपितः अस्ति। तो मतेऽस्मिन् साक्षात्कारः दुष्यन्तोऽयं शकुन्तला विषयकरतिमान् इत्यादि है। अत्र उच्यते प्रागवद धर्म्यंसे लौकिकः वर्तते आरोप्यांसे तु अलौकिकः अस्ति। धर्मी यत्र वास्तव दुष्यन्तः वर्तते।
वास्तवः अयं दुष्यन्तः शकुन्तला विषयगरतिमान्। अत्र दुष्यन्तः अस्ति धर्मी, यतो हि पूर्वम् उक्तं सावच्छिन्ना विशेष्यता, धर्मिता उच्यते, सावच्छिन्नं विशेष्यं धर्मी कथ्यते। दुष्यन्तः धर्मी अस्ति, तत्र धर्मिता वर्तते, यतो हि दुष्यन्तः शकुन्तला विषयकरतेः विशेष्यः भवति। शकुन्तलादि विषयकरतिनिष्ठ प्रकारता निरूपिता विशेष्यता वर्तते दुष्यन्ते, सा दुष्यन्तनिष्ठा विशेष्यता दुष्यन्तत्वेन अवच्छिन्ना अस्ति। अतः धर्मी पदेन अत्र लौकिकः दुष्यन्तः ग्राह्यः। तो धर्मी यह वर्तते वास्तव दुष्यन्तः तस्य अंशः, अर्थात तस्य धर्मः विशेषणभूतः यह रत्यादि भावः वर्तते, स रत्यादि भावः लौकिकः अस्ति, लोक प्रसिद्धः स दुष्यन्तः वर्तते। तब प्रागवत धर्म्यंसे अयं साक्षात्कारः लौकिकः अस्ति, किंतु आरोप्यांसे अयम् अलौकिकः वर्तते। नटे प्रतीयमानः यः रत्यादि रूपः अंशः अस्ति, स तु अलौकिकः अस्ति, अलौकिकः साक्षात्कारः वर्तते। तो अयम् दुष्यन्तः शकुन्तला विषयगरतिमान् इति यह साक्षात्कारः यः वर्तते, स साक्षात्कारः धर्म्यंसे लौकिकः अस्ति, एवं आरोप्यः यः वर्तते रत्यादि भावः तदंसे अलौकिकः वर्तते। कारणं तत्र नटे रत्याद् देह ज्ञानं यद् वर्तते तज्ज्ञानं काव्य बोध्य रति ज्ञान रूपेण सन्निकर्षेण उत्पन्नं वर्तते। केवल नट विषयकं यत् ज्ञानं वर्तते तत्तु लौकिकं वर्तते, यतो हि सामाजिकस्य चक्षुषा नटेन सन्निकर्षः वर्तते, इंद्रिय सन्निकर्षः वर्तते। अत्र रक्षसाक्षात्कारे दुष्यंत रूपेण नटः प्रतीयते। अतः अत्र नटः यः वर्तते सधर्मी पदेन ग्राह्यः यदि, तर्हि तद्धर्म्यंसे नट रूप दुष्यंत धर्म्यंसे अयं साक्षात्कारः लौकिकः अस्ति। एवं च आरोप्यः यः वर्तते तत्र अंशः रत्यादि रूपः
तम अंशम आदाय अयम साक्षात्कारः अलौकिकः वर्तते। यथा इदम रजतम इत्यत्र इदम रजतम इति यः साक्षात्कारः भवति, अस्य साक्षात्कारस्य दो अंशो वस्तः। एका शुक्तिः वर्तते, अपरम रजतम वर्तते। तो रजतांशे रजत ज्ञानम यत्र भवति तत्र रजत ज्ञानम रजत स्मरण रूप ज्ञान लक्षण सन्निकर्षेण जातम अस्ति। अतः रजतांशम आदाय इदं ज्ञानम अलौकिकम वक्तुम शक्यते, यतो हि अलौकिक सन्निकर्षेण एतद् जातम। किंतु सुक्तिकांशम आदाय इदं ज्ञानम भ्रमात्मकः यः वर्तते साक्षात्कारः, स भ्रमात्मकः साक्षात्कारः लौकिकः अस्ति। तथैव अत्रापि वर्तते शकुन्तला विषयक रतिमान अयम। तो अयम पदेन दुष्यन्तत्वेन गृहीतः यः वर्तते नटः, स तस्य ज्ञानम इंद्रियार्थ सन्निकर्षजन्यम। अतः नट रूपम अंशम आदाय अयम साक्षात्कारः लौकिकः उच्यते। एवं आरोप्याः ये तत्र धर्माः सन्ति तान् धर्मान् रत्यादीन् आश्रित्य अयम साक्षात्कारः अलौकिकः उच्यते। एवं न्यायमते यत्र भ्रमात्मकं ज्ञानं भवति तत्र अंशभेदेन भ्रमात्मके ज्ञाने उभय व्यवहारः कर्तुं शक्यते। यद्यपि यत्र ज्ञानद्वयं, किंतु ज्ञानम् अत्र एकत्वेनैव स्वीक्रियते। अतः भ्रमः इति भ्रमात्मकम् एकं ज्ञानं स्वीक्रियते। मीमांसक मते तो द्वयोः ज्ञानयोः भेदाग्रहः। नटांशस्य ज्ञानं प्रत्यक्षं, रत्यादि रूपस्य अंशस्य ज्ञानं तु वर्तते स्मरणात्मकम् इति मीमांसक मतेन द्वयोः ज्ञानयोः भेदस्य ग्रहः न भवति। अस्तु, अत्र दार्शनिकी प्रक्रिया अनेकधा मीमांसक प्रीत्यापि वक्तुं शक्यते, किंतु पंक्तिः या कथयति तदनुसारेण, पंक्तिः यत् कथयति तदनुसारेण अयमेव अर्थः जातः यत् रसपदार्थः दुष्यन्तादीनामेव रत्यादिः अस्ति। तस्य दुष्यन्तादिगतस्य रत्यादेः नटे भ्रमः भवति। एवं भ्रम विषयः, भ्रांति विषयः यः नटगतः रत्यादिः तस्य
एव आस्वादः अर्थात भ्रमः एव वर्तते। नटगर्तरत्यादेः आस्वादो नाम साक्षात्कारो नाम अत्र भ्रमः एव वर्तते। वस्तुतस्तु दुष्यन्तादिगतः एव रत्यादिः रसपदार्थः अस्ति। एवं दृश्यकाव्ये दुष्यन्तादिगतः रत्यादिः नटे आरोप्य साक्षात् क्रियते, किंतु श्रव्य काव्यं भवति तर्हि काव्य पाठकः कश्चित् भवति, तो काव्य पाठके एव तत्र दुष्यन्तादिगतानां रत्यादीनाम् आरोपः भवति। एवं आरोपितायाः रतेः आरोपितानां रत्यादि भावानां साक्षात्कारः सामाजिकैः क्रियते। अतः मूले नटे इति काव्य पाठके इत्यस्यापि उपलक्षणं वर्तते। एवं भट्टलोल्लटेन यह रसपदार्थः उक्तः, तस्य रसपदार्थस्य आस्वादः साक्षात्कारः कथं भवति? स साक्षात्कारः भ्रमात्मकः वर्तते इति पंडितराजेन अत्र प्रतिपादितम्। इत्थम् अस्मिन् पंचमे मतेपि रसपदार्थ रत्यादिः एव अस्ति, किंतु स दुष्यन्तस्य रत्यादिः अस्ति। नायकस्य अनुकार्यस्य अनुकार्यः स भवति यस्य अनुकरणं क्रियते। तो दुष्यन्तादीनाम् अनुकरणं नटः करोति, अतः अनुकार्याः दुष्यन्तादयः सन्ति। तो अनुकार्यगतः यः रत्यादिः स एव रसपदार्थतया अत्र उक्तः, किंतु तस्य आस्वादः नटे यः साक्षात्कारः स भ्रमात्मकः इति प्रतिपादितम्। पूर्वमपि अभिनवगुप्तमते भट्टनायकमते रच्च एवं च नव्यमते रत्यादिः एव रसः। केवलं मध्ये यच्चतुर्थं मतम् आयातं तत्र रसपदार्थः बोधः स्वीकृतः। इत्थं मध्य भट्टलोल्लट सम्मतं यत् रसस्वरूपं वर्तते तत्सम्बद्धः च ग्रन्थः, तस्य विवेचनं विहितम्। अस्तु अद्य एतावत्।